शांतिनाथ भगवान की जय। ओम नमः सिद्धेभ्यः, ओम नमः सिद्धेभ्यः, ओम नमः सिद्धेभ्यः। श्री वीतरागाय नमः। ओम नमो हरते भगवते श्रीमते पार्थिव तीर्थंकराय द्वादश गण परिवेष्टाय शुक्ल ध्यानाय पवित्राय सर्वज्ञाय स्वयंभू सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोके मही व्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत सुखाय अनंत वीराय त्रिलोके वशंकराय सत्य ज्ञानाय सत्य ब्राह्मणे धणेन्द्र फंडल मंडल मंडिताय ऋष्यारिका श्रावक श्राविका प्रमुख चतुसंगोत्सर्ग विनाशनाय घाती क्रम विनाशनाय अघाती क्रम विनाशनाय अपवयम मृत्युम रतिकामं सर्वोपसर्गं क्रोधं सर्वविघ्नं सर्वभयं सर्वराज्यभयं सर्व अग्निभयं सर्वशत्रुभयं सर्वचोर। श्री श्रद्धम बलायु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं अढ़म नमो संपूर्ण। ओम नमो हरते भगवते श्रीमते प्रक्षीणाशेष दोष कल्मषाय दिव्य तेजो मूर्ते नमः। श्री शांतिनाथाय शांतिकराय सर्व पापनाशनाय सर्व विघ्न विनाशनाय सर्व रोगोपसर्ग मृत्यु विनाशनाय सर्व प्रकृतक क्षुद्रोपद्रव विनाशनाय सर्व डामर विनाशनाय ओम राम ह्रीं ह्रूं ह्रों अशिवषाय नमः। सर्व देशस्य चतुर्विसंगस्य तथैव सर्व विश्वस्य तथैव मम शांति धाराकर्ता नाम श्रीमान गौरव जी, रजनी जी, मेरू जी, श्रेष्ठी श्रीमान रविकांत जी सपरिवारस्य, मंजू जी, ज्ञानधर्म गुरुकुल छात्र छात्रा सपरिवारस्य एवं अभयदानम सपरिवारस्य सर्व शांति कुरु कुरु तुष्टिं कुरु कुरु पुष्टिं कुरु स्वाहा। शांति शिरोद्र जिनेश्वर शासनानां शांति निरंतर तपो भवितानां शांति कसाय जय व्यवर्ति भैववानां शांति स्वभाव महिमाने मुंगतानां संपूजिकानां प्रतिपालकानां यतीन्द्र सामान्य तपोधनानां देशस्य राष्ट्रस्य।